तृतीयं त्रिशरणेन सह पञ्चशीलं धम्मं याचामि अनुग्रहं कृत्वा शीलं ते त्वे भन्ते। द्वितीयं ओकासहं भन्ते त्रिशरणेन सह पञ्चशीलं धम्मं याचामि अनुग्रहं कृत्वा शीलं ते त्वे भन्ते। तृतीयं ओकासहं भन्ते त्रिशरणेन सह पञ्चशीलं धम्मं याचामि अनुग्रहं कृत्वा शीलं ते त्वे भन्ते। यमहं वदामि तं वदेता अहं भन्ते। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। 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 शरणं गच्छामि। बुद्धं शरणं गच्छामि। धम्मं शरणं गच्छामि। धम्मं शरणं गच्छामि। संघं शरणं गच्छामि। संघं शरणं गच्छामि। बुद्धं शरणं गच्छामि। द्वितीयंपि बुद्धं शरणं गच्छामि। तृतीयंपि धम्मं शरणं गच्छामि। द्वितीयंपि धम्मं शरणं गच्छामि। तृतीयंपि संघं शरणं गच्छामि। द्वितीयंपि संघं शरणं गच्छामि। तृतीयंपि बुद्धं शरणं गच्छामि। तृतीयंपि बुद्धं शरणं गच्छामि। तृतीयंपि धम्मं शरणं गच्छामि। तृतीयंपि धम्मं शरणं गच्छामि। तृतीयंपि संघं शरणं गच्छामि। तृतीयंपि संघं शरणं गच्छामि। त्रिशरणागमन सम्पूर्णा आं भन्ते। पाणातिपाता वेरमणि सिक्खापदं समादियामि। पाणातिपाता वेरमणि सिक्खापदं समादियामि। अदिन्नदाना वेरमणि सिक्खापदं समादियामि। अदिन्नदाना वेरमणि सिक्खापदं समादियामि। कामेषु मिच्छासरा वेरमणि सिक्खापदं समादियामि। कामेषु मिच्छाचारा वेरमणि सिक्खापदं समादियामि। मुसावादा वेरमणि सिक्खापदं समादियामि। मुसावादा वेरमणि सिक्खापदं समादियामि। सुरामेरय मज्जप्रमादठान वेरमणि सिक्खापदं समादियामि। सुरामेरय मज्जपमादठाना वेरमणि सिक्खापदं समादियामि। साधु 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 इमं त्रिशरणेन सद्धिं पञ्चशीलं धम्मं सदुकं सुरक्षितं कृत्वा अपमादेन शीलं सम्पदेत। आं भन्ते। साधु साधु साधु। सत्संपन्न शील संपन्न उपासक उपासिका एवं शील पंचशील के शील प्रतिष्ठित होते एवं बुद्ध वंदना करेंगे। बुद्ध वंदना करने से पहले हम बुद्ध मूर्ति को प्रतिष्ठापन करेंगे। तो सब उपासक उपासिका हाथ जोड़ के 3 बार नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। मयं भन्ते मयं भन्ते मय्या संसरकन्तारो दुःखातो उसनथाय निब्बान सच्छि करणथाय इमां बुद्ध प्रतिबिंब देव मनुष्य पूजनथाय वंदनथाय इमस्मि गृहे पतिष्ठापयामि। मयं भन्ते मय्या संसरकन्तारो दुःखातो उसनताय निब्बानं सच्छि करणथाय इमां बुद्ध प्रतिबिंब देव मनुष्य पूजनथाय वंदनथाय इमस्मि पतिष्ठापयामि पूजेमि पूजेमि पूजेमि। साधु साधु साधु। सभी उपासक उपासिका एकत्र होकर बुद्ध वंदन के लिए हाथ वन्नगन्धा गुणोपेतं कुसुमसन्तति पूजयामि श्रीपादो सरोरुहे पूजे बुद्धं कुसुमेन मेनं पुण्येन मेतेन लभामि मोक्षं। पूर्वं विलायति यथा इदं मे कायो तथा याति विनाशभावः मनसानपदितेन दीपेन तममदंसिना। त्रिलोकदीपं सम्बुद्धं पूजयामि तमोनुदं सुगन्धिकाय वदनं अनन्तगुणगन्धिना सुगन्धिना गन्धेन पूजयामि तथागता बुद्ध धम्म च संघं सुगततनुभव धातवो धातुगर्भे लङ्काय जम्बुदीपे तिदसपुरवरे नागलोके सतूपे सब्बे बुद्धस्स बिम्बे सकलदशदिशे केशलोमादिधातु वन्दे सब्बे विबुद्धं रसबलतनुजं बोधिचैत्यं नमामि वन्दामि चैत्यं सब्बं सब्बनानेषु प्रतिष्ठित शारीरिक धातु महाबोधि बुद्धरूपं सकलं सदा। निसिन्नो वा सब्बरी विजयं अखा पत्तो सब्बयुतं सत्ता वन्दे तं बोधिपादपं। इमे हेते महाबोधि लोकनाथेन पूजिता अहं पिते नमस्सामि बोधिराजा नमस्ते बोधिराजा नमस्ते बोधिराजा नमस्ते। इति पिसो भगवा अरहं सम्मा सम्बुद्धो विद्याचरण संपन्नो सुगतो लोकविदो अनुत्तरो पुरीसधम्मसारथि सत्ता देव मनुस्सानं बुद्धो भगवाति स्वाकातो भगवता धम्मो संदिठिको अकालिको एहि पस्सिको उपनायको अचत्तं वेदितव्यो विन्युहिति सुपटिपन्नो भगवतो सावक संगो उजुपटिपन्नो भगवतो सावक संगो न्यायपटिपन्नो भगवतो सावक संगो सामिचि पटिपन्नो भगवतो सावक संगो। इदं चत्तारि पुरुषयुगानि एष भगवतो सावक संगो। पाहुनय्यो पाहुनय्यो दक्खिनय्यो अंजलि करणीयो अनुत्तरं कुय्यं केतं लोकस्साति धम्मानुधम्मपटिपत्तिं बुद्धं पूजयामि। इमाय धम्मानुधम्मपटिपत्तिं धम्मं पूजयामि। इमाय धम्मानुधम्मपटिपत्तिं संघं पूजयामि। इमाय पटिपत्तिया जाति जरा व्याधि मरणं महापरिमुच्यसामि। सकल विद्यं विदुरयानं देवरूपं सुजीवं निमलचक्षु गभीरघोषं गौरवर्णं सुखाय अभयचित्तं निभयकामं सुरतधम्मं सुपेमं विरतराजं सुजननेतं भीमरावं सरामि भीमरावं सरामि भीमरावं सरामि। साधु वरदान तु अद्य कुलभूषण तु भीमराजा सबल विद्यापति ज्ञान सतसंगति शास्त्र शासन्मति बुद्धि तेजा पंकजानरवरा रतन स्वजन उद्धरा भगवंत अंसाकरा भक्त काजा सवदार संगरी शास्त्रधरिता करी कापला अरिउरी रौद्ररूपा मुक्तिपदकोनता जिन स्मृती जाळिता उदाईला अगतिगा मार्ग साधा राष्ट्रघटना कृती शोभते भारती महामानव बोलती सार्थ संज्ञा शरण बुद्धासमी शरण धम्मासमी शरण संघासमी। भीमराजा भीमराजा भीमराजा। साधु साधु साधु। परिवाहाय सर्व संपत्ति सिद्धिया सब दुःख विनाशाय सबवाय विनाशाय सब रोग विनाशाय सब अंतराय विनाशाय सब उपद्रव विनाशाय भवे दीर्घायु दायक चित्त पूजो करित्वान परित्रा। कृतो मंगलं। साधु साधु साधु। समन्ता सकवालेषु अत्र गच्छन्तु देवता सतम्मा मुनिराजस सुनन्तो सकमुखदा धम्मा सवनकालो अयं वदन्ता धम्मा सवनकालो अयं वदन्ता परिता सवनकालो अयं वदन्ता। नमो तस्सा भगवतो वरहतो सम्मा सम्बुद्धस्सा। नमो तस्सा भगवतो वरहतो सम्मा सम्बुद्धस्सा। नमो तस्सा भगवतो वरहतो सम्मा सम्बुद्धस्सा। ए संत संत सित्ताति शरण शरणा एतानुकंकरेवा भूमा भूमा सदेवा गुणगण गहना देवता सर्वकाला एते अयन्तु देवा वरकनकमये मेरुराजे वसन्तो सन्तो सन्तो सयेतु मुनिवर वचनं सोतुमग्गं सुमया सप्तेषु चक्रवालेषु यक्कदेवाच्च ब्रह्मणो यं मे कथं कुयं सर्व सम्पत्ति साधकं सभ्येतं अनुमोदित्वा समग्र शासने रता पमादरहिता भवन्तु आहारकासु विशेषतो शासनस्य उडी भवतु सर्वदा शासनपि सलोकच्च देवा रक्षन्तु सर्वदा। परिवारहि अत्तनो अनिला सुमना भवन्तु सर्वे अतिभिः राजतो वा सुरतो वा मनुष्यतो वा अमनुष्यतो वा अज्ञिकतो वा उदकतो वा पिशाचतो वा खनकतो वा कंटकतो वा नककतो वा जनपद रोगतो वा असद्धम्मतो वा असन्दिठतो वा अस्सपुरीसतो वा चण्डहति अस्समीग अहिविचिगमनि सम्पदेते अच्छतरसुकरमहेशयकं नभयतो वा ननरुगतो वा ननन्तरायतो वा नानायुपद्रवतो वा अरक्कङ्गनहन्तो देवता एतेन सच्चवचेन होति देवतु सर्वदा एतेन सच्चवचेन सर्वदुःखा विनाशतो एतेन सच्चवचेन होतु ते जय मङ्गलम्। साधु साधु साधु। महाकारुणिको नाथो हितय सर्वपाणिनां कृत्वा पारमि वत्तु सम्बोधिमुत्तमां एतेन सच्चवज्जेन होतु ते जय मङ्गलम्। जयन्तो बुधियमूले सैकलं नन्दिवर्धनो एवं तुयं जय होतु जय सुजय मङ्गले। सकत्वा बुद्धरतनां उत्तमं वरं हितं देवा मनुष्याणां बुद्धतेजेन सुत्तिना नासन्तु पार्थवा सर्वे दुःखमोपशमन्तु मे। सकत्वा धम्मरतनां उत्तमं वरं परिल्लाहोपशमानं धम्मतेजेन सुत्तिना नासन्तु पार्थवा सर्वे वायवोपशमन्तु मे। सकत्वा सङ्घरतनां उत्तमं वरं आहुनय्यं पाहुनय्यं संगते चेन सोत्तिना नासन्तु पद्दवा सब्बे रोगवोपासमिन्तु मे यं किञ्चे रतनं लोके विज्जति विविधाकुतो रतनं बुद्धसमन्नत्ति तस्मसु ते भवन्तु ते यं किञ्चे रतनं लोके विज्जति विविधाकुतो रतनं धम्मसमन्नत्ति तस्मसु ते भवन्तु ते यं किञ्चे रतनं लोके विज्जति विविधाकुतो रतनं सङ्घसमन्नत्ति तस्मसु ते भवन्तु ते नत्ति मे शरणं अयं बुद्धो मे शरणं वरं एतेन सच्चवचेन होतु ते जयमङ्गलम् नत्ति मे शरणं अयं धम्मो मे शरणं वरं एतेन सच्चवचेन होतु ते जयमङ्गलम् नत्ति मे शरणं अयं संघो मे शरणं वरं एतेन सच्चवचेन होतु ते जयमङ्गलम्। सब्बितेयो विभजन्तु सर्वरोगो विनश्यतु माते भवन्तु अन्तरायो सुखी दीर्घायुको भव भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वभूतानुभावेन सदा स्वस्ति भवन्तु ते भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वधर्मानुभावेन सदा स्वस्ति भवन्तु ते भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वसङ्घानुभावेन सदा स्वस्ति भवन्तु ते। नक्कयक्कभूतानां पापग्रह निवारणं परितस्सानुभावेन होतु ते समुपद्रवे यं दुर्निमित्तं अवमङ्गलं च यो समनापो च पुनः सद्दो पापं गहोतु स विनायकन्तं बुद्धानुभावेन विनाशमिन्तो यं दुर्निमित्तं अवमङ्गलं च यो समनापो च पुनः सद्दो पापं गहोतु स विनायकन्तं धम्मानुभावेन विनाशमिन्तो यं दुर्निमित्तं अवमङ्गलं च यो समनापो च पुनः सद्दो पापं गहोतु स विनायकन्तं संघानुभावेन विनाशमिन्तो एतेन सच्चवचेन स्तुतिते होतु सर्वदा एतेन सच्चवचेन सर्वदुःखा विनश्यतु एतेन सच्चवचेन होतु ते जयमङ्गलम्। यं मङ्गलं ददासाये चिन्तयिंसु सदेवका सुत्तानं नति गच्छन्ति यत्ततिं संसमङ्गलम् देशितं देवदेवेन सर्वपापविनाशनं सर्वलोकहिततायं मङ्गलं तं वनामहे। एवं विसूतं एकं समयं भगवा समर्पय विहरति चेतवनयानाथपिण्डिकस्य आरामे अतको यत्र देवता विकन्ताय रत्तिया अविकन्तवन्न केवल कप्पं जेतवन सेत्वा येन भगवा तेनुपसङ्गमित्वा भगवन्तं अभिवादित्वा एकमन्तं अट्ठासि एकमन्तं टिकाकोसा देवता भगवन्तं गाथाय च भासि बहुदेव मनुष्यस्य मङ्गलानि अचिन्तयो आकङ्कमारसुत्तानं ब्रूहि मङ्गलम् उत्तमान् असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमम्। पतिरूपदेशवासु च पुब्बे च कतपुण्यता अत्तसम्मापनिधि स एतं मङ्गलमुत्तमं। सच्चं च सीपं च विनयो च सुशिक्षितो सुभाषिता च यावाचा एतं मङ्गलमुत्तमं। माता पितुपट्टानं पुत्रदारस्य सङ्गहो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमं। दानं च धम्मचर्या च ज्ञातकानां च संगहो अनवज्यानि कम्मानि एतं मङ्गलमुत्तमं। विरति पापा मज्जपानाश्च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमं। च निवातो च सन्तुष्टि च कथयता कालेन धम्मसवना एतं मङ्गलमुत्तमं। कन्ति च सोवच सदा समनानं च दर्शनं कालेन धम्मसाकच्छ एतं मङ्गलमुत्तमं। तपो च ब्रह्मचर्या च अर्यसच्चान दर्शनं निब्बाण सच्च क्रिया च एतं मङ्गलमुत्तमं। धम्मेहि चित्तं यस न कम्पति अशोकं विरजं खेमं एतं मङ्गलमुत्तमं। एतादृशानि कत्वानं सब्बत्म पराजिता सब्बत सोति गच्छन्ति तं तेषां मङ्गलमुत्तमं। सच्च वचेन भूषिते होतु सर्वदा एतेन सच्च वचेन सर्वदुःखं विनशतु एतेन सच्च वचेन होतु ते मङ्गलम्। सन्ति भूतमहिद्दिगा तेऽपि तु मे अनुरक्षन्तु आरोग्येन सुखेन च। दक्षिणस्मिन् दिशावाके सन्ति देवमहिद्दिगा तेऽपि तु मे अनुरक्षन्तु आरोग्येन सुखेन च। पश्चिमस्मिन् दिशावाके सन्ति नागमहिद्दिगा तेऽपि तु मे अनुरक्षन्तु आरोग्येन सुखेन च। उत्तरस्मिन् दिशावाके सन्ति याकमहिद्दिगा तेऽपि तु मे अनुरक्षन्तु आरोग्येन सुखेन च। पुरत्तिवेन दटारतो दक्षिणेन विरोधो पश्चिमेन विरूपको विरोयुत्तरं दिशां चत्वारो ते महाराज लोकपालय शस्तिनो तेऽपि तु मे अनुरक्षन्तु आरोग्येन सुखेन च। आकाशटा सपुम्मट्टा देवनागा महेन्द्रिका तेऽपि तु मे अनुरक्षन्तु आरोग्येन सुखेन च। इद्धिमन्तु सये देवा वसन्तु हितशासने तेऽपि तु मे अनुरक्षन्तु आरोग्येन सुखेन च। इच्छितं गच्छितं तुयं कृपमेव समेजतु पुरेन्तु चित्तसङ्कल्प चन्द्रवन्नुरसूयसा। इच्छितं गच्छितं तुयं सभ्यमेव समेजतु पुरेन्तु चित्तसङ्कल्पो मानि ज्योतिरसूयता। अभिवदानशीलस्य निसंवदपचायिनो चत्वारो धम्मवड्डन्ति आयुर्वनं सुखं बलम्। आयु आरोग्य सम्पत्ति सक सम्पत्तिमेव स ततोऽपि निब्बाण सम्पत्ति इमिना ते समेजतु। साधु साधु साधु।